सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। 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 सर्वकल्याणदातारं
सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम्
अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम्
आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्।
सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं
सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम्
अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम्
आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्।
सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्। सर्वकल्याणदातारं सर्वापत्कनमारुतम् अपारकरुणामूर्तिम् आञ्जनेयं नमाम्यहम्।